श्रीमहालक्ष्मीस्तोत्रम् पुरन्दर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततम् महालक्ष्मी नमो नमः पद्मपत्रेक्षणाय च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्वत्स्वरूपिण्यै सर्वाद्राध्यै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षधात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यनिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठेया या या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीनृपालये गृहलक्ष्मीश्च गृहिणा गेहे च गृहदेवता सुरभिस्सागरे जाता दक्षिणायज्ञकामिनी अतिथिर्देवमाता त्वम् कमला कमलालया स्वाहा त्वं च हविर्दाने गव्यदाने स्वदा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदा शुभा परमार्थ दा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वम् भस्मीभूतमसारगम् जीवन्मृतं च विश्वम् च शश्वत् सर्वं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणा त्वं च कारणरूपिणी यथा मातास्तनन्दाना शिशूनां शैशवे सजा तथा त्वम् सर्वदा माता सर्वेषाम् सर्वरूपदः मातृहीनस्तनान्दस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वम् माम् प्रसन्ना भवाम्बिके वैरिग्रस्तम् च विषयम् देहि मह्यम् सनातनी अहम् यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानम् देहि च धर्मम् च सर्वसौभाग्यमीप्सितम् प्रभावञ्च प्रतापम् च सर्वाधिकारमेव च जयम् पराक्रमम् युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुलगनैः सह प्रणनामसाश्रुनेत्रो चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चकृपरिहारम् सुरार्ते च पुनः पुनः देवेभ्यश्च वरम् दत्त्वा पुष्पमाला मनोहरम् केशवाय ददौ लक्ष्मीः सन्तुष्टा सुरसंसती ययुर्देवाश्च सन्तुष्टाः स्वस्वम् स्थानम् च नारद देवी ययौ हरे स्थानम् ऋष्टाक्षीरोदशायिनः ययदुश्चैव स्वगृहम् ब्रह्मशानौ च नारद दत्त्वा शुभाशिषम् तौ च प्रीतिपूर्वकम् इदम् स्तोत्रम् महापुण्यम् सन्ध्यम् यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवे नृणाम् सिद्धस्तोत्रम् यदि पठेत् वासमे गन्तु सन्ततम् महासुखीकराजेन्द्रो भविष्यति न संशयः